श्रीमद् रामायणे सुन्दरकाण्डे द्वाविंशः सर्गः। सीताया वचनं श्रुत्वा परुषं राक्षसाधिपः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां। यथा यथा सान्द्वयिता वश्यस्त्रीणां तथा तथा यथा यथा प्रियं वक्ता परिभूतस्तथा तथा सन्नियच्छति मे क्रोधं त्वयि कामः समुद्दितः। द्रवतो मार्गमासाद्य हयानिव सुसारथिः वामः कामो मनुष्याणां यस्मिन् किल निबध्यते जने तस्मिन् त्वनुग्रोशः स्नेहश्च किल जायते। एतस्मात् कारणात् न त्वां घातयामि वरानने वदार्हाम् अवमानार्हां मिथ्या प्रव्रजिते रतां परुषाणि वाक्यानि यानि यानि ब्रवीषि मां तेषु तेषु वधो युक्तः तव मैथिलीदारुणः। एवमुक्त्वा तु वैदेहीं रावणो राक्षसाधिपः क्रोधसम्भ्रमसंयुक्तः सीतामुत्तरमब्रवीत् द्वौ मासौ रक्षितौ यौ मे यो वधिस्ते मया कृतः। ततः शयनमारोह मम त्वं वरवर्णिनि त्वाभ्यामूर्ध्वं तु मासाभ्यां भर्तारं मामनिच्छति। मम त्वां प्रातराशादम् आलपन्ते महानसे तां दर्ज्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं देवगन्धर्वकन्यास्ता विषेदुर्विपुलेक्षणाः ओष्ठप्राकारैरपरा वक्त्रैर्नेत्रैस्तथा पराः सीताम् आश्वासयामासुः तर्जितां तेन रक्षसा। ताभिराश्वासिता सीता रावणं राक्षसाधिपम् उवाच आत्महितं वाक्यं वृत्तशौण्डीर्यगर्वितं नूनं न ते जनः कच्चित् अस्ति निःश्रेयसे स्थितः निवारयति यो न त्वां कर्मणोऽस्मात् विगर्हितात् मां हि धर्मात्मनः पत्नीं शशीमिव शशीपतेः त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापि कः राक्षसाधम रामस्य भार्याममिततेजसः। उक्तवानसि यत्पापं क्व गतस्तस्य मोक्ष्यसे यथा तृप्तश्च मादङ्गः शशश्च सहितो वने तदा द्विरदवद्रामः त्वं नीचशशवत् स्मृतः सत्वं इक्ष्वाकुनाथं वै क्षिपन्निह न लज्जसे चक्षुषोर्विषयं तस्य न तावदुपगच्छसि इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गले क्षितौ न पतिते कस्मात् मामनार्यनिरीक्षतः। तस्य धर्मात्मनः पत्नीं स्नुषां दशरथस्य च कथं व्याहरतो मां ते न जिह्वा व्यवशीर्यते असन्देशातु रामस्य तपसाच्चानुपालनात् न त्वां कुर्मि दशग्रीव भस्मार्हतेजसा न अपहर्तुम् अहं शक्या तस्य रामस्य धीमतः विधिस्तव वधात्ताय विहितो नात्र संशयः। शूरेण धनदप्रात्रा बलैः समुदितेन च अपोह्य रामं कस्माद्धि दारचौर्यं त्वया कृतं। सीताया वचनं श्रुत्वा रावणो राक्षसाधिपः विवृत्य नयने क्रूरे जानकीम् अन्ववैक्षत नीलजीमूतशङ्काशो महाभुज शिरोधरः सिंहसद्वगदि श्रीमान् दीप्तजिह्वाग्रलोचनः चलाग्रमुकुटभ्रांसुः चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरः
तप्ताङ्गदविभूषणः श्रोणीसूत्रेण महता मेचकेन सुसंवृतः अमृतोत्पादनद्देन भुजगेनेव मन्दरः त्वाभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे अचलसङ्काशः शृङ्गाभ्यामिव मन्तरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्याम् अशोकाभ्यामिवाचलः सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान् श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः अवेक्षमाणो वैदेहीं कोपसंरक्तलोचनः उवाच रावणः सीतां भुजङ्गैव निःश्वसन् अनयेनाभिसम्पन्नम् अर्थहीनम् अनुव्रते नाशयाम्यहमद्य त्वां सूर्यसन्ध्यामिवोजसा इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिदेश ततः सर्वा राक्षसीर्घोरदर्शनाः एकाक्षीम् एककर्णां च कर्णप्रावरणां तथा गोकर्णीं हस्तिकर्णीं च लम्बकर्णीम् अकर्णिकां हस्तिपादश्वपाद्यौ च गोपतीं पादचूलिकाम् एकाक्षीम् एकपादीं च पृथुपादीमपादिकाम् अतिमात्रशिरोग्रीवाम् अतिमात्रकुचोदरीम् अतिमात्रस्य नेत्रां च दीर्घजिह्वामजिह्विकाम् अनासिकां सिंहमुखीं गोमुखीं सूकरीमुखीं यथा मद्वशका सीता क्षिप्रं भवति जानकी तथा कुरुत राक्षस्यः सर्वा क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च सामदानादिभेदनैः आवर्जयत वैदेहीं दण्डस्योद्यम् अनेन च इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः काममन्युपरीतात्मा जानकीं पर्यतर्जयत् काममन्युपरीतात्मा जानकीं पर्यतर्जयत् उपगम्य ततः क्षिप्रं राक्षसी धान्यमालिनी परिष्वज्य दशग्रीवम् इदं वचनमब्रवीत् मया क्रीड महाराज सीतया किं तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वर नूनमस्या महाराज न दिव्यान् भोगसत्तमान् विददात्यमरश्रेष्ठः तव बाहुबलार्जितान् अकामां कामयानस्य शरीरमुपतप्यते इच्छन्तीं कामयानस्य प्रीतिर्भवति शोभना एवमुक्तस्तु राक्षस्या समुच्छिष्टस्ततो बली प्रहसन्मेघसङ्गाशः राक्षसः स निवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीं ज्वलद्भास्करवर्णाभं प्रविवेश निवेशनं देवगन्धर्वकन्या च नागकन्या च सर्वतः परिवार्य दशग्रीवं विविशुस्तद्गृहोत्तमम् समैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिभत्स्य रावणः विहाय सीतामदनेन मोहितः स्वमेव वेश्म प्रविवेश भास्वरम् इत्याशे श्रीमद् रामायणे सुन्दरकाण्डे 12 सर्गः। श्रीहरे नमः। श्रीहरे नमः। श्रीहरे नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।